भुजपटलं स्फोटयन्तं हरन्तं दीप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रनन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरतं नीक्षन्तं घूर्णयन्तं करनिकर सते दिव्यसिंहं नमामि इति श्री ब्रह्मांड पुराणी।
कामं तं तं प्राप्नोत्य संशयम्।
विशापहरणं परं ब्रह्मराक्षसयक्षाणां दूरोत्सारणकारणं भूज्यवाताळपत्रे वाकवचं लिखितं शुभं करोले द्रुतं येन सिद्धियो कर्म सिद्धयः विदितजं क्षेपयन्तं क्षिपन्तं क्रलन्तं रोषयन्तं दिशि दिशि सततं संहरन्तं भरतं वीक्षन्तं घूर्णयन्तं करनिकर सतये दिव्यसिंहं नमामि इति श्री नृसिंह कवचम्।
नरसिंह कवचम प्रह्लाद मुखमंडलम।
क्षेपयन्तं क्षेपयन्तं